धूपं दर्शयामि धूपानन्तं नीराञ्जनन्तं आचमनीयं समर्पयामि धूपानन्तं नीराञ्जनन्तं आचमनीयं समर्पयामि रक्षां धारयामि धूपमाग्रापयामि धूपानन्तं नीराञ्जनन्तम् आचमनीयं समर्पयामि रक्षां धारयामि इदं वाराहि देवतायै इदं नमः धूपानन्तं नीराञ्जनन्तम् आचमनीयं समर्पयामि रक्षां धारयामि इदं वाराहि देवतायै इदं नमः वाराहि देवतायै नमो नमः यदाक्षं कुडकण्डं कदरीफल नैवेद्यं नैवेद्ययामि इदं कदरीफल नैवेद्यं नैवेद्ययामि यदाक्षं कुडकण्डं कदरीफल नैवेद्यं नैवेद्ययामि इदं वाराहि देवतायै नमो नमः सर्वं वाराहि देवतायै इदं नमः नमो वयं विष्णुनाय कुर्महे समेकामां कामकामाय नित्यं कामेश्वरो विष्णुवराय कुबेराय विष्णुवराय महाराजाय ते नमः कर्पूरदीप नीराञ्जनन्तम् आचमनीयं समर्पयामि ओं राजाधिराजाय प्रसक्तसायिनेः नमो वयं विष्णुनाय कुर्महे समेकामां कामकामाय नित्यं कामेश्वरो विष्णुवराय कुबेराय विष्णुवराय महाराजाय ते नमः कर्पूरदीप नीराञ्जनन्तम् आचमनीयं समर्पयामि रक्षां धारयामि ओं राजाधिराजाय प्रसक्तसायिनेः नमो वयं विष्णुनाय कुर्महे समेकामां कामकामाय नित्यं कामेश्वरो विष्णुवराय कुबेराय विष्णुवराय महाराजाय ते नमः जयस्तेषां भुजस्तेषां पराभवः तेषां लाभस्तेषां जयस्तेषां भुजस्तेषां वाराहि देवतायै नमो नमः प्रसीद मम प्रिया इदं